निमित्तं वर्तते विभक्त्यव्यवहित पूर्वत्वं तापः न अत्वस्य निमित्तं। तर्हि इदानीं सन्निपात परिभाषया टाप् प्रत्ययः न स्यात्। कुतः? सन्निपात लक्षण विधिरनिमित्तं तद्विघातस्य। इदानीं अत्वस्य निमित्तं वर्तते विभक्त्यव्यवहित पूर्वत्व विशिष्ट प्रकृति। विभक्त्यव्यवहित पूर्वत्व विशिष्ट प्रकृति ही अत्वस्य निमित्तं वर्तते। यदि अत्वम् इत्युक्ते अकारः टाप् प्रत्ययस्य उत्पत्तौ निमित्तः स्यात्, तथा सति स्वस्य अर्थात अत्वस्य निमित्तं यत् विभक्त्यव्यवहित पूर्वत्व विशिष्ट वैशिष्ट्यं तस्य नाशः स्यात्। अतः सन्निपात लक्षण विधिरनिमित्तं तद्विघातस्य इत्यनया परिभाषया अत्र टाप् प्रत्ययः न स्यात् इति प्रश्नः। तर्हि उच्यते यत् अत्र टाप् प्रत्ययस्य निमित्तम् अकारः भविष्यति। कुतः? सन्निपात परिभाषायाः अनित्यत्वात्। सन्निपात लक्षण विधिरनिमित्तं तद्विघातस्य इयं परिभाषा अनित्या वर्तते। अत्वस्य निमित्तं वर्तते विभक्त्यव्यवहित पूर्वत्व वैशिष्ट्यं, माने विभक्त्यव्यवहित पूर्वत्व विशिष्ट प्रकृति द्वि इति अत्वस्य निमित्तं। सन्निपातः, सन्निपातः इत्युक्ते विभक्त्यव्यवहित पूर्वत्व विशिष्ट द्वि इति सन्निपातः। सन्निपातः लक्षणं यस्य विधेः, लक्षणम् इत्युक्ते निमित्तं, तर्हि सन्निपातः कस्य विधेः निमित्तम् आसीत्? अत्वविधेः। त्यदादीनामः इति सूत्रेण विधीयमान अत्वविधेः निमित्तम् आसीत् सन्निपातः पूर्वापरिभाव रूपः संबंधः। यदा विभक्तौ अग्रे प्रकृतिः पूर्वं तदा त्यदादीनामः इति सूत्रेण अत्वं भवति। एवञ्च समभिव्यहारः प्रकृति प्रत्ययोः समभिव्यहारः संबंधः सन्निपात पदेन उच्यते। तर्हि अत्र संबंधः विभक्त्यव्यवहित पूर्वत्व विशिष्ट द्वि अयं संबंधः वर्तते। अस्य संबंध अयं संबंधः अत्वोत्पत्तौ निमित्तं भवति। यदा विभक्तौ परतः द्वि शब्दः भवति तदा तस्य इकारस्य स्थाने अकारादेशो भवति। अतः अकारस्य उत्पत्तौ कस्य सन्निपातस्य निमित्तत्वं वर्तते? विभक्त्यव्यवहित पूर्वत्व विशिष्ट प्रकृतित्व रूपस्य सन्निपातस्य निमित्तत्वं वर्तते। यदि टाप् प्रत्ययः स्यात् तथा सति द्व आ औ इति स्थितिः स्यात्। द्व आ औ इति स्थितिः स्यात्। तर्हि इदानीं विभक्त्यव्यवहित पूर्वत्वं प्रकृतौ न वर्तते। अत्र एकदेश विकृतम् अनन्यवत् इति न्यायेनापि विभक्त्यव्यवहित पूर्वत्वं प्रकृतौ अस्ति इति वक्तुं न शक्यते। यतोहि एकादेशः न जातः, मध्ये टाप् अस्ति खलु, सः व्यवधायकः वर्तते। अतः विभक्त्यव्यवहित पूर्वत्वं प्रकृतौ न वर्तते। तस्मात् टाप् प्रत्ययस्य उत्पत्तौ अकारः अदन्तत्वं निमित्तं न भविष्यति सन्निपात परिभाषया इति चेत् न। दीक्षिताः वदन्ति यत् सन्निपात परिभाषा अनित्या। कुतः? तर्हि न यासयोः इति ज्ञापकात् एकं सूत्रं वर्तते। न यासयोः, या सा इति प्रथमान्तस्य अनुकरणं। न यासयोः सूत्रं वर्तते। न इति अव्ययपदं, यासयोः इति षष्ठी द्विवचनान्तं पदं। तर्हि न यासयोः इति सूत्रेण यका तका इत्यादि स्थले
प्रत्ययस्थात् कात् पूर्वस्य इदाप्य सुपः इति सूत्रेण प्राप्तस्य इत्वस्य निषेधः क्रियते। इदानीं न यासयोः इति सूत्रघटक यासयोः इति पदस्य सिद्धिः भवितुं न अर्हति। कुतः? या सा इति पदं लुप्त प्रथमान्तं वर्तते। कस्य? स्त्रीलिंगे यत् प्रातिपदिकात् जायमानं यद् रूपं या, तत् प्रातिपदिकात् स्त्रीलिंगे जायमानं यद् रूपं सा, तयोः रूपयोः अनुकरणं कृत्वा अनुकरण स्थले भेद विवक्षा पक्षञ्च आश्रित्य या सा इत्यनयोः प्रातिपदिक संज्ञाञ्च विधाय ओस् विभक्तौ न यासयोः इति रूपस्य सिद्धि। इदानीम् अनुकार्यस्य प्रसिद्धि स्यात् तदा एव अनुकरणं कर्तुं शक्यते खलु। तर्हि अनुकरणमस्ति या सा, अनुकार्यं किं वर्तते? या, स्त्रीलिंगे प्रथमा विभक्तौ एकवचने या इति अनुकार्यं वर्तते। यदि अनुकार्यं क्वचित् प्रसिद्धं स्यात् तदा तत् अनुकर्तुं शक्यते। अनुकार्यं यदि अप्रसिद्धं तदा तस्य अनुकरणं कर्तुं न शक्यते। तर्हि अनुकार्यं कदा प्रसिद्ध्यति? यदा सन्निपात परिभाषा न प्रवर्तयिष्यते तदा एव अनुकार्यं प्रसिद्धिम् एष्यति। इदानीं यत् शब्दात् सुविभक्तौ अत्वे कृते अत्रापि यदि सन्निपात परिभाषा विरोधात् टाप् न स्यात् तर्हि या इति रूपं न स्यात्। या इति रूपाभावे यासयोः इति पदस्य सिद्धिः न स्यात्। अतः भगवतः पाणिनेः कृतः यासयोः इति निर्देश एव ज्ञापकः वर्तते यत् सन्निपात परिभाषा अनित्या। अनित्या इत्यस्य अर्थः यत्र अस्याः परिभाषायाः प्रवृत्तौ सत्याम् इष्टं रूपं न सिद्ध्यति तादृशस्थले इयं परिभाषा न प्रवर्तते। एवं खलु। अतः अत्र द्वे इति शब्द सिद्धि प्रसंगेपि सन्निपात परिभाषायाः अप्रवृत्त्या द्व इत्यस्मात् अदन्तात् प्रातिपदिकात् टाप् प्रत्ययः भविष्यति। एवं खलु। इति शब्दरत्नकारैः उक्तम्। अत्र न इति मनोरमाकारैः उक्तम्। अत्र शब्दरत्नकारैः उच्यते यत् न यासयोः इत्यस्याः परिभाषायाः अनित्यत्वाच्च इति मूले उक्तम्। तर्हि समुच्चयार्थकस्य च शब्दस्य प्रयोगः कुत्र भवति? यत्र द्वयोः हेतुः निरूपणं स्यात् तत्रैव च शब्दस्य प्रयोगः। अत्र तु एक एव हेतुः निरूपितः परिभाषायाः अनित्यत्वात्। अनित्यत्वरूपः एक एव हेतुः निरूपितः। अतः हेत्वन्तरा निरूपणात् च शब्दस्य प्रयोगस्य असंगतिः इत्यत आह शब्दरत्ने इति भैरवी टीकायां भैरवमिश्रेण। च शब्दस्तु हेतौ। च शब्दः अत्र समुच्चयार्थकः न वर्तते। भैरवी टीकायां हेत्वन्तरस्य अनिरूपणात् चकारासंगतिं चकारासंगति स्यात् इत्यतः च शब्दः हेतौ। पाठः न प्राप्तः? अस्ति अस्ति। च शब्दः हेतु। चिन्ता मास्तु, पाठः वर्तते। यद् वर्तते तदेव अहं वदामि। तर्हि अत्र च शब्दः हेतौ अस्ति। अर्थात् अत्र च शब्दः समुच्चयार्थकः न वर्तते, अपितु च शब्दः हेत्वर्थकः।
कुत्र एकदेशस्य कुत्र विकारः जातः? कस्य एकदेशः अस्ति? यासा इत्यस्य अस्ति। इदानीं कस्याम् अवस्थायां भवान् किञ्चित् बुद्ध्वा यदि चिन्तयति चेत् सम्यक् भवति। कस्यां परिभाषायां सन्निपात परिभाषायाः विरोधः आपादितः? द्व आ औ इत्यवस्थायाम्। इदानीम् अत्र आकारः कस्य स्थाने विकारः वर्तते? भो इदानीं टाप् प्रत्ययः कस्यचित् स्थाने न जातः। अयं प्रत्ययः वर्तते खलु। द्व इत्यस्मात् अदन्तात् अयं परः वर्तते। कस्यचित् स्थाने अयं न जातः वर्तते। अतः विकारपदेन अस्य न ग्रहणम्। विकारपदेन कदा स्यात्? यदा द्व आ इति स्थिते सवर्ण दीर्घे कृते पूर्वपरयोः स्थाने एकादेशः यदा जाता द्वा, तदा एकदेश विकृतमनन्यवत् इति न्यायेन द्वि इति प्रकृतिग्रहणेन द्वा इत्यस्य ग्रहणं कर्तुं शक्यते। इदानीं का स्थितिः अस्ति? द्व आ औ। अत्र टाप् प्रत्ययः कस्य स्थाने विकारः वर्तते? पूर्वपरयोः स्थाने एकादेशेन द्व टा अर्थात आ औ इत्यवस्थायां सन्निपात विरोधः अस्ति न वा? तर्हि अयं विरोधः कथं वारयितुं शक्यते? परिभाषायाः अनित्यत्वम् अन्तरेण। एकादेशः कदा भवति? टाप् प्रत्ययानन्तरम् एकादेशः। तर्हि यदा टाप् प्रत्ययः उत्पन्नः, उत्पन्न टाप् प्रत्ययेन सन्निपात विरोधः प्राप्तः, तर्हि सन्निपात विरोधः स्वस्य निवृत्त्यर्थं कथम् एकादेशं प्रतीक्षेत? एकादेशस्य प्रतीक्षां किमर्थं करिष्यति? एकादेशः भविष्यति तदा मम विरोधस्य वारणं भविष्यति। किमर्थं प्रतीक्षां करिष्यति? यदा द्व आ औ इति स्थितिः वर्तते तदानीमेव सन्निपात विरोधः प्राप्तः। इदानीम् अतः विरोधात् टाप् प्रत्ययः न भविष्यति इति प्रश्नः। तस्य समाधानं सन्निपात परिभाषा अनित्या वर्तते। विभक्ति सन्निपात कृतमपि यदाद्यत्वं प्रापो निमित्तं सन्निपात परिभाषायाः अनित्यत्वात् ययासयोः इति ज्ञापकाच्च इति भावः इयादेशे अजादो यः इयादेशः अस्य शब्दरत्नं समापयन् अनित्यत्वे प्रमाणमाह न यासेति चो हेतौ एवं सम्यक् अग्रे इयादेशः इति अजादो यः इयादेशः विहितः स उपसर्जनत्वे पुंसि विद्यमानस्य स्त्रीशब्दस्य औसादिषु चतुर्ष्वेव न तु अन्यत्र। इदानीम् इयादेशः कुत्र कुत्र भवति? सस् औ अम् औ ओस् इति चतुर्षु एव सिद्धान्तकौमुद्याम् अस्ति खलु। सिद्धान्तकौमुद्याम् इयादेशः कारिकया प्रतिपादितः कुत्र कुत्र भवति? चतुर्षु एव। अम् प्रत्यये परतः, औ प्रत्यये परतः, शस् प्रत्यये परतः, ओष् प्रत्यये परतः एवं खलु। तत्रैव इयादेशः यङादेशः भवति, अन्यत्र न। तर्हि अत्र इयादेशः इत्युक्ते अजादि विभक्तौ परतः। अजादि विभक्तौ परतः इत्युक्ते चतुर्षु अजादिषु विभक्तिषु परतः यः इयादेशः। इयादेशः इत्युक्ते पुंसि विद्यमानस्य शब्दस्य यः इयादेशः प्राप्तः सः इयादेशः चतुर्ष्वेव। चतुर्षु इत्युक्ते त्रिशब्दस्य औषादिषु इत्युक्ते ओस् औ शस् अम् इति चतुर्षु एव भवति इत्यर्थः, न तु अन्यत्र। अन्यत्र त्रिशब्दस्य यङादेशः अन्यत्र अजादि प्रत्यये परतः, नी प्रत्यये परतः, ङसि प्रत्यये परतः, ङस् प्रत्यये परतः न भवति इत्यर्थः।
पूर्वोक्तैः कुतो न भवति तर्हि उच्यते गुण नाभावादिभिः क्वचित् गुणः प्राप्तः क्वचित् नाभावः प्राप्तः क्वचित् नसिंहसोश्च इति सूत्रेण एकादेशः प्राप्तः तर्हि तैः विधिभिः यङादेशः बाधितो वर्तते अतः पारिशेषात् चतुर्षु अम् औ शस् ओस् इति चतुर्षु अजादि विभक्तिषु परत एव स्त्री शब्दस्य यङादेशः भविष्यति इति फलितार्थम् इदं कथनं वर्तते। न्येयङ्वङ् स्थानावस्त्री इति सूत्रं वर्तते। न यङ्वङ् स्थानावस्त्री अस्य सूत्रस्य सिद्धान्तकौमुद्याम् अर्थः भट्टोजि दीक्षितैः कृतः यङ् वङोः स्थितिः ययोः तौ ईदूतौ नदीसंज्ञौ वा नदीसंज्ञौ न स्तः अर्थात यं वङोः स्थानीभूतौ यौ ईदूतौ तयोः नदीसंज्ञा न भवति इति सूत्रस्य सिद्धान्तकौमुद्याम् अर्थः। इदानीं भट्टोजि दीक्षितैः उच्यते यत् न्येयङ्गवङ्ग स्थानावस्त्री स्थान इत्यत्र अधिकरण अर्थे ल्युट् प्रत्ययः वर्तते। तिष्ठतो ययोः इति स्थानं यदा स्था धातु वर्तते स्था धातोः करणाधिकरणयोश्च इति सूत्रेण अधिकरण अर्थे ल्युट् प्रत्ययः वर्तते। तिष्ठतो ययोः इति स्थानः तौ स्थानौ यङ् वङोः स्थानौ इति यङ् वङ् स्थानौ षष्ठी तत्पुरुष समासः। सिद्धांत कौमुद्यां तु यङ् वङोः स्थितिर् ययोः तौ यौ ईदूतौ इति फलितार्थ कथनं वर्तते। शब्दार्थस्तु स्थान शब्दे करणाधिकरणयोश्च इति सूत्रेण अधिकरण अर्थे ल्युट् प्रत्ययः वङ् यङ् वङ् इत्यनेन साकं स्थान शब्दस्य षष्ठी तत्पुरुष समासः। एवञ्च यङ् वङ् निष्ठ आधेयता निरूपित अधिकरणताश्रयत्वेन क्वचित् दृष्टः न अवगतम्। स्थान शब्दे अधिकरण अर्थे ल्युट् प्रत्ययः अस्ति खलु तर्हि स्थानम् इत्यस्य अर्थः स्थित्यधिकरणम्। स्थानम् इत्यस्य अर्थः किं कः स्थित्यधिकरणम्। अधिकरणम् इत्युच्यमाने तत्र अधिकरणता भवति। अधिकरणता आधेयता निरूपितैव भवति। अधिकरणता आधे निरूपित इति न ज्ञायते। निरूपित भवति पृष्ठे ज्ञायते निरूपित। भट्टजी भवान् जानाति न जानाति सम्यक्तया न वा जानाति।